हरिः ॐ मा आनो भद्राः क्रतवो जन्तु विश्वतो दधासो अपरीतास उद्भिदः देवानो यथा सदमिद्विहे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासो मतिर्ऋजूयता देवानं गुन्रातिरविनो निवर्ततां मा देवानं गुंसंशमुपसे दिवा वयं देवान आयुः प्रतिरन्तो जीवसे तां पूर्वयानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमश्रिधम् अर्यमरन् वरुणगुं सोममस्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेखजं तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतमयो भुवस्तदश्विना शृणुतं धिष्ण्यायुवं तमीशानं जगतस्तस्थुखस्पतिं धियं जिन्वमवसे होमहे वयं पूखानो यथा वेदसामसद्वृधे रक्षिता पायुर्दब्धः स्वस्तये स्वस्ति न इन्द्रो वृधश्रवाः स्वस्ति नः पूखा विश्ववेदाः स्वस्ति नस्तारिक्षौ अरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु पृषदश्वामरुतः पृष्णिमातरः शुभं यावानो विदते सुजग्मयः अग्निजिह्वामनवः सौरचक्षुषो विश्वेनो देवा अवसा गमन्निः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाच्छभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुं सस्तनु भिर्यसेमहि देवहितं यदायुः सतमेन्नु शरदो अन्ति देवा जत्राश्चक्रायरसन् तनूनां पुत्रासो यत्र पितरो भवन्ति मानो रीरिषतायुर्गन्तोः अदितिर्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वदेवा अदितिः पञ्चजना अदितिर्जातमदितिर्नित्वं द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिवनस्पतयः शान्तिर्विश्वदेवा शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततोनु अभयं कुरु सन्नः कुरु प्रजाभ्योऽभ्ययन्नः पशुभ्यः सुशान्तिर्भवतु। ॐ श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणी हिरण्यगर्भाभ्यां नमः। सचिपुरदर्भाभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वासुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। ओम सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। ओम विश्वेशं माधवं दुण्डी दण्डपाणि च भैरवं वन्दे काशीगुहा गंगा भवानी मणिकर्णिकां मा वक्रतुण्ड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा लाभस्तेषां जयस्तेषाम्। ओम सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशतानि नामानि यपटे शृणुयादपि
विद्यारम्भे विवाहे च प्रवेशे च निगमे तथा संग्रामे संकटे चैव विघ्नः तस्य न जायते। शुक्लाम्बरं धरं देव शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायते सर्वविघ्नोपशान्तये। अभिप्सताथ सिद्धार्थ पूजयतो यः सुरासुरः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदयस्थो भगवान् मङ्गलायं तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां हृदयस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धनः तत्र श्रीविजयो भूतिर्ध्रुवा नीति मतिर्ममः। अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम्। स्मरेत सकलं कल्याणं भाजनं यत्र जायते पुरुषं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिशन्तु न सिद्धिं ब्रह्मेशान जनार्दनः। ॐ श्रीमन्महागणाधिपतये नमः।